नमः हरि ओम ओम नमस्ते रुद्रमन्यव उतोत ईशवे नमः नमस्ते अस्तु धन्वने बाहुभ्याम तते नमः यात ईश शिवतमा शिवं बभूवते धनः शिवासरव्या यातवतया न रुद्रमृडया याते रुद्रशिवा तनोरघोरा पापकाशिनी तया नस्तनवासन्तमया गिरिशन्ताभिजाकृषीः यामिषुं गिरिसन्तः स्तेभ्य वर्षस्तवे शिवाङ्गिर्तताङ्कुरमाहिकुं शेपुरुषञ्जगतो शिवेन वचसा त्वा गिरिसाच्छावदामसि यथा न सर्वमिज्जगत यक्ष्मगं सोना असुतो अद्य वोचसे वक्तात् प्रथमो देव्योऽभिषेकः अहेकश्च सर्वान् जम्भयन् सर्वाश्च यातु धान्यः असो व्यस्ताम्रो अरुण उत बभ्रश्च मङ्गलः ये क्षेमागुं रुद्रा अभितो दीक्षिताः सहस्रशो वैशाखं हेडैमहे असव्यावसर्पति नीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्न दुहात्यः उतैनं विश्वाभूतानि सदुष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीडुषे अथो यस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमञ्चधन्मनस्तुभयोरात्मीयोज्यां याश्च ते हस्त इषवः परहता भगवो बवा तावतद्देवहस्तकं सहस्राक्षं सेदे निशीर्य शल्यानामुखा शिवो नः समना भव विद्यन्थनः कपर्दिनो विशल्यो मानवागुम् उत अनेसन्नस्येषव आभुरस्य सङ्गतिः याते हेतुर्मेडुष्टमास्ते बभूवते धनुः तयास्मान् विश्वदक्ष्मी आवर्भुजा नमस्ते अस्त्वायुधाया नाददाय जिष्णवे उभाभ्यां तते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्त विश्वतः अथो यैषदस्तवारे अस्मिन्निधेहितं नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय मानस्तोकेतनये मान आयुषमानो गोषमानो अश्वेशरीरिजः वीरान्मानो रुद्रभावितोऽवधीरविस्मन्तो नमसा विधेमते आरात्ये गोग्नमतपूर्जज्ञे छेद्वीरायुषं नमस्मेते अस्तो रक्षा च नो अधि च भुक्ष्यता च न सर्मेच्छिद्विवाहाः सहशतं कर्तसवन्यवानं मृगन्न भीममुपहत्नमुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मिन्नवन्तु सेनाः परिणवरुद्रस्य हेतर्वणत्परित्वे सुधर्मतिरघायोः अवस्थिरामघवद्भ्यस्तु नोष्टमेडुष्टुतोकायतनयाय मृडया मेडुष्टमशिवतमः शिवो नः सुमना भवा परमे वृक्षाय आयुधं निधान कृत्यं वसान आगहि विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रकं हेतयोन्नवन्तु ताः नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः शृङ्गाय च सुपतये च नमः उग्राय च भीमाय च नमः अग्रे वधाय च दोरे वधाय च नमः हन्त्रे च हनीयसे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तीर्थ्याय च कूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय च तरणाय च मातार्याय च लाद्याय च नमः शुष्प्याय च भेन्याय च नमः सुगत्याय च प्रवाक्याय च नमः हिरण्याय च प्रपथ्याय च द्योः शान्तिरन्तरिक्षगं शान्तिः पृथिवी शान्तिरापः शान्तिः रोगयः शान्तिः वनस्पतयः शान्तिः ऋषिदेवाः शान्तिः सर्वगुं शान्तिः शान्तिः स्वामा शान्तिरेधि यतो यथा समीहसे ततो न अभयङ्कर सन्नः कर प्रजाभ्यो वयन्नः शान्तिर्भवतु सर्वारिष्ठा शान्तिर्भवतु।